पयात्रिदेवता हरिथिर गौरी सौभाग्य सुधारण हृद् सौभाग्य द्रव्या समर्पयाम शुकुचोड़ समर्पयाचारा गंगा बलभद्रपुष्पाणी समर्पयापचारा नमस्कार समर्पया वस्त्रोप्रथे समर्पयाथे चंद्रमयाथे अक्षता अच्छा समर्पया ऋतुकालोद नानविधपरीमलपत्रपुष्पाजलि ना समर्पयाल बे माल्यादीन मई प्रभा माया ऋता पुष्पा प्रतिष्यता गुरुपांद काम्याम कुंकूर्ण समर्पया ನಮಸ್ಕಾರ ಪುಷ್ಪಾಂಜಲಿ ಆತ್ಮೀಯರೇ ನಮಸ್ಕಾರ ಜ್ಯೋತಿಷ ದಾರಿದೀಪ ಯೂಟ್ಯೂಬ್ ಚಾನಲ್ಗೆ ಸ್ವಾಗತ ಈ ಕೂಡಲೇ ನಮ್ಮ ಜ್ಯೋತಿಷ ದಾರಿದೀಪ ಯೂಟ್ಯೂಬ್ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿರಿ ಹಂಗೆ ಶೇರ್ ಮಾಡಿರಿ ಲೈಕ್ ಮಾಡಿರಿ ಅಭಿಪ್ರಾಯಗಳನ್ನು ಕಮೆಂಟ್ ಬಾಕ್ಸ್ನಲ್ಲಿ ತಿಳಿಸ್ರಿ ಮುಂದಿನ ನೋಟಿಫಿಕೇಷನ್ಗಾಗಿ ಬೆಲ್ ಬಟನನ್ನು ತಪ್ಪದ ಕ್ಲಿಕ್ ಮಾಡಿರಿ Shri Krishna, Mangalam garudajja, Mangalam punjabi गणान्त्वगणपतिगुम्हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आ न शृण्वन्नोतिभिः सीतसादनम् आसत्येन रजस वर्तमानो निवेशयन्नमृतम् मर्त्यम् च हिरण्ययेन देवो याति भुवन विपश्यन् अग्निन्दोतम् वृणीमहे होतारम् विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् येषामीशे पशुपतिः पशूनाञ्चतुष्पदमुत चद्विपदा निष्क्रितो यञ यज्ञियम् भागमेतुरायस्पोषाय जमानस्य सन्तु ओ प्रत्यधिदेवता सहिताय आदित्याय नमः ओ प्यायस्व समेतु ते विश्वतः सोम वृष्णियम् भव अप्सु मे सोमो विश्वशम्भुवमापश्च विश्वभेषजीः गौरे मीमायसलीला एकपदी द्विपदी स चतुष्पदी अष्टापदी नवपदी बभूवुषी सहस्राक्षरपरमे व्योमन् ओ अधिदेवता प्रत्यधिदेवता सहिताय सोमाय नमः ओ अग्निर्मूर्ध्वादिवः ककुत्पतिः पृथिव्या अयम् अपागुम् रेतागुंसि जिन्वती स्यो ना पृथिविभवा निवेशनी यच्छ नः शर्म क्षेत्रस्य पतिना वयगुम् हिते जयामसि गामश्वम् पोषयित्मासनो मृडातीदृशे ओ अधिदेवताप्रत्यधिदेवतासहिताय अङ्गारकाय नमः ओ उद्बुद्ध्यस्वाग्ने प्रतिजागृह्येण मिष्टा पूर्ते स गुंसु जेथामयम् च पुनः कृण्वगस्त्वा पितरम् युवानमन्वा तागुंस्येत्वयितम् तुमेतम् इदम् विष्णुर्विचक्रमेऽत्रेधानिदधे पदम् समूढमस्य पागुम् सुरे विष्णो रराटमसि विष्णोः पृष्ठमसि विष्णोऽस्न्यत्रे स्थो विष्णो स्यूरसि विष्णो अर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ओ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः ओ बृहस्पते अतियदर्यो अर्हाद्युमद्विभाति क्रतुमज्जनेषु यद्धीत यच्चपसर्त प्रजात तदस्माशुद्रविनन्द्ये हि चित्रम् इन्द्रमरुत्व इह पाहि सो अपि तस्य तव प्रणीति तव शूरशर्मन्नावि विवासन्ति कवयः सु ब्रह्मजज्ञानम् प्रथमम् पुरस्ताद्विषीमतः सुरुचो वेन आवह स बुद्धिया उपमा अस्य विष्ठा सतश्च योनिमसतश्च विवहा अधिदेवता प्रत्यधिदेवता सहिताय बृहस्पतये नमः mm. ओ प्रवः शुक्राय भाणवे भरद्वम् हव्यम् मतिम् चाग्नये सुपूतम् यो दैव्यानि मानुषा जनो गुंषी अन्तर्विश्वानि विद्मना जिगाति इन्द्राणी मासुनारिषु सुपत्नी महमश्रवम् न ह्यस्य अपरम् च न जलसामरते पतिः इन्द्रम्बो विश्वदस्परिहवामहे जनेभ्यः अस्माकमस्तु केवलः ओ अधिदेवता प्रत्यधिदेवता सहिताय शुक्राय नमः ॐ शन्नो देवीरभिष्टय आपो भवन्तु पीतये शयोरभिस्रवन्तु प्रजापते प्रजापतेन त्वदेतान्यो विश्वजातानि परिता बभूव यत्कामास्ते जुगुमस्तन्नो अस्तु वयग्रस्यमपतयोरयेण यमयमप्रस्तरमाहि सीदाङ्गिरोभिः पितृभिः संविधानः आत्त्वा मन्त्रा आः कविशस्तावहन्ते न राजन् हविषमादयस्व ओम् प्रत्यधिदेवता सहिताय शनैश्चराय नमः ॐ कयानश्चित्र आभुवदूती सदा वृधः mm. सखा कया सचिष्ठया वृता आयङ्गौः पृश्निरक्रमे पुनः पितरम् च प्रयन् प्रयान्सुवः यत्ते देवे निरृतिरबन्धदामग्रीवास्वविचत्यम् इदम् ते तद्विश्याम्यायुषोणमध्यादथा जीवः पितुमद्धि प्रमुक्तः ओ प्रत्यधिदेवता सहिताय राघवे नमः केतुम् केतवे पेशो मर्या अपेशसे समुषद्भिरजायथाः ब्रह्मा देवानाम् पदवेः कवीनामृषिर्विप्राणाम् मयुषो मृगाणाम् श्येनो गृधिरा नागस्वधितिर्वनानागुंसोमः पवित्रमत्येति रेभन्ने स चित्रचित्रञ्चितयन् तमस्मे चित्रक्षत्रचित्रतमम् मयोधा चन्द्रम् व्रयिम् पूर्वीरम् ब्रहन्तम् चन्द्रचन्द्राभिर्गृणते यूवस्व ओ अधिदेवताप्रत्यधिदेवता सहितेभ्यः केतुभ्यो नमः आदित्यादिनवग्रहदेवताभ्यो नमो नमः